पौरुषमैश्वर्यं यदनुग्रहभाजनः इत्थं व्यवसिताहन्तु मृषयोर्वेनं पुंकृतैर्वेनं हतमच्युतोचति एकदा मुनयस्ते तु सरस्वत्सलिलाप्लुताः हुत्वाग्नीन् सत्कथाश्चक्रुरुपविष्टाः सरित्तटे वीक्षोत्थितां स्तरोत्पातानाहुर्लोकभयङ्करान् अप्यभद्रमनाथायादस्युभ्यो न भवेद्भुवः एवं वृषन्तर्षयो धावतां सर्वतो दिशम् पांसुः समुत्थितो भूरिश्चोराणामभिरुम्पताम् तदुपद्रवमाज्ञाय लोकस्य वसुलुम्बताम् भर्तर्युपरते तस्मिन्नन्योन्यं च जिघांसताम् चोरप्रायं जनपदम् हीनसत्त्वमराजकम् ऋषिणः ब्राह्मणः समदृक्षान्तो दीनानां समुपेक्षकः स्रवते ब्रह्म तस्यापि भिन्नभाण्ड कृष्णोतिः ह्रस्वाङ्गो ह्रस्वबाहुर्महाहनुः ह्रस्वपां निम्ननासाग्रो रक्ताक्षस्ताम्रमूर्धजहणे पारमहंस्यां संहितायां चतुर्थस्कन्धे पृथुचरिते निशभ्यां मध्यमानाभ्यां मिथुनं समपद्यत तद्दृष्ट्वा मिथुनं जातमृषयो ब्रह्मवादिनः सम्भूतिः पुरुषस्यानपायिनी अयन्तु प्रथमो राज्ञां पुमान् प्रथयिता यशः पृथुर्नाम महाभूषणभूषणा अर्चिर्नाम वरारोहा पृथुमेवावरुन्धति एष साक्षाद्धरेरंशो जातो लोकरिरक्षया इयं च तत्परा हि श्रीर्नुजज्ञेन पितॄणाङ्गणाः ब्रह्मा जगद्गुरुर्देवैः सह सत्यपुरेश्वरैः वैन्यस्य दक्षिणे हस्ते दृष्ट्वा चिह्नं गदाभृतः पादयोररविन्दं च तं वै मेने हरेः कलां यस्या प्रतिहतं चक्रवंशस्य परमेष्टिनः तस्याभिषेक आरब्धो ब्राह्मणैर्ब्रह्मवादिभिः अभिषेचनिकान्यस्मै आजह्वः सर्वतो जनाः सरित्समुद्रागिरयो नागागावः खगामृगाः द्यौः क्षितिः सर्वभूतानि समाजह्रोपायनम् सोऽभिषिक्तो महाराजः सुवासाः साध्वलं कृतः पत्न्यार्चिशालं कृतया विरेजेग्निरिवापरः तस्मै जहारधनदो हैमं वीरवरासनं वरुणस्तलिलस्रावमातपत्रं शरिप्रभम् वायुश्च वालव्यजने धर्मः कीर्तिमयीं स्रजन् इन्द्रः किरीटमुत्कृष्टं दण्डं संयमः ब्रह्मा ब्रह्ममयं वर्म भारत